समर्पयामि तथा दूर्वांकुरान् बिल्वपत्राणि काण्डात् प्रयोहन्ति वरुपरि देवानो दूर्वे प्रदमुदरेण सुदेन दात्रिणत्रिपुराकारत्रिनेत्रत्रयायुधं त्रिदेवाभ्रमन् बिल्वपत्रं स्वार्पणम् नमः सूर्याय च पद्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सस्याय च नमो नादेयाय विशल्यो मानवामुरामे संगस्यराहिकवा पुनस्येकाङ्गति मङ्गलमाला कुलिकालुकायै कपालमाला कृतशेखराय दिव्याम्बरायै जगदाम्बराय नमः शिवायै च नमः शिवाय पारकीरहरिसमुद्रस्यद्वाच्र्या उन्नयामि समापो अग्निरग्मकः काली वीरो काली ज्योतिर्लिंगेभ्यो नमः इमान् बिल्वपत्रान् समर्पयामि विजयापत्रांश्च समर्पयामि धतूरपुष्पाणि समर्पयामि मन्दारपत्राणि धतूरपत्राणि च समर्पयामि धतूरफलानि वैरफलं च समर्पयामि ततः अहिरिव भोगैः पत्रे शिवाय एकेन परिवाधमानः Bye.